Sundarakandam, 48th Sarga, from Sloka 31 to 61. Sharanamagratastasya punas samabhivartata prasarya hastau hanuman utpapata nilatmajaha tavu bhauvega sampanno ranakalma visharadau sarvabhuta manograhi चक्रतुल्युद्धमुत्तमं हनुमतो वेदनराक्षसोऽन्तरं न मारुतिस्तस्य महात्मनोऽन्तरं परस्परं निर्विषहौ बभूवतुः समेत्यतो देवसमानविक्रमौ तदस्तु लक्ष्ये स विहन्यमाने सरेष्वमोघेषु च सम्पतत्सु जगामचिन्तामहती महात्मा समाधिसंयोगसमाहितात्मा ततो मतिं राक्षसराजसूनुः चकार तस्मिन् हरिवीरमुख्ये अवध्यतां तस्य कपे समीक्ष्य कथं निगच्छेत् इति निग्रहार्थं ततः पैतामहं वीरः सोऽस्त्रम् अस्त्रविदाम्बरः सन्दधे सुमहातेजाः तं हरिप्रवरं प्रति अवध्योऽयमिति ज्ञात्वा तमस्त्रेणास्त्रतत्त्ववित् निजग्राह महाबाहुः मारुतात्मजमिन्द्रजित् तेन बद्धस्ततोऽस्त्रेण राक्षसेन स वानरः अभवन्निर्विचेष्टश्च पपात च महीतले ततोऽत बुद्ध्वा स तदस्त्रबन्धं प्रभो प्रभावाद्विगतात्मवेगः पितामहानुग्रहमात्मनश्च विचिन्तयामास हरिप्रवीरः ततः स्वायम्भुवैर्मन्त्रैः ब्रह्मास्त्रम् अभिमन्त्रितं हनुमान् चिन्तयामास वरदानं पितामहात् न मेऽस्य बन्धस्य च शक्तिरस्ति विमोक्षणे लोकगुरो प्रभात् इत्येवमत्वा विहितोऽस्त्रबन्धो मयात्मयोनेरनुवर्तितव्यः सवीर्यमस्त्रस्य कपिल्विचार्य पितामहानुग्रहमात्मनश्च विमोक्षशक्तिं परिचिन्तयित्वा पितामहाज्ञामनुवर्तते स्म अस्त्रेणापि हि बद्धस्य भयं मम न जायते पितामहमहेन्द्राभ्यां रक्षितस्यानिलेन च ग्रहेण चापि रक्षोभिः महान् मे गुणदर्शनः राक्षसेन्द्रेण संवादः तस्मात् गृह्णन्तु मां परे स निश्चितार्थः परवीरहन्ता समीक्ष्यकारी विनिवृत्तचेष्टः परैः प्रसह्याभिगतैर्निगृह्य ननादतैस्तैः परिभर्त्स्यमानः ततस्तं राक्षसा दृष्ट्वा निर्विचेष्टमरिन्दमं बबन्धुशनवल्कैश्च द्रुमचीरैश्च संहतैः सरोचयामास परैश्च बन्धनं प्रसख्य वीरैरभिनिग्रहं च कौतूहलान् मां यदि राक्षसेन्द्रो द्रष्टुं व्यवस्येदिति निश्चितार्थः सबद्धस्तेन वल्केन विमुक्तोऽस्त्रेण वीर्यवान् अस्त्रबन्धः स चान्यं हि न बन्धम् अनुवर्तते
अतेन्द्रजित्तु द्रुमचीरबद्धं विचार्य वीरकपिसत्तमं तं विमुक्तमस्त्रेण जगामचिन्तां नान्येन बद्धो ह्यनुवर्तते स्त्रम् अहो महत्कर्णकृतं निरर्थकं स राक्षसैर्मन्त्रगतिर्विमृष्टा पुनश्च नास्त्रे विगतेऽस्त्रमन्यत् प्रवर्तते संशयिता स्म सर्वे अस्त्रेण हनुमान् मुक्तो न आत्मानम् अवबुध्यत कृष्यमानस्तु रक्षोभिः तैश्चैर्बद्धैर्निपीडितः हन्यमानस्ततः क्रूरै राक्षसे काष्ठमुष्टिभिः समीपं राक्षसेन्द्रस्य प्राकृष्यत स वानरः अथ इन्द्रजित्तं प्रसमीक्ष्य मुक्तम् अस्त्रेण बद्धं द्रुमचीरसूत्रैः यदर्शयत्तत्र महाबलं तं हरिप्रवीरं सगनाय राज्ञे तं मत्तमिव मातङ्गं बद्धं कपिवरोत्तमं राक्षसा राक्षसेन्द्राय रावणाय न्यवेदयन् कोऽयं कस्य कुतो वात्र किं कार्यं को व्यपाश्रयः इति राक्षसवीराणां तत्र संजिगिरे कथाः हन्यतां दह्यतां वापि भक्ष्यताम् इति चापरे राक्षसाः तत्र संक्रुद्धाः परस्परमथा ब्रुवन् अतीत्यमार्गं सहसा महात्मा स तत्र रक्षोधिपपादमूले ददर्श राज्ञः परिचारवृद्धान् गृहं महारत्नविभूषितं च स ददर्श महातेजा रावणकपिसत्तमं रक्षोभिर्विकृताकारैः कृष्यमानमितस्ततः राक्षसाधिपतिं चापि ददर्श कपिसत्तमः तेजोबलसमायुक्तं तपन्तमिव भास्वरं सरोषसंवर्तितताम्रदृष्टिः दशाननस्तं कपिम् अन्ववेक्ष्य अथोपविष्टान् कुलशीलवृद्धान् समादिशतं प्रतिमन्त्रिमुख्यान् यथाक्रमं तैः स कपिर्विपृष्टः कार्यार्थमर्थस्य च मूलमादौ निवेदयामास हरीश्वरस्य दूतः सकाशादहमागतोऽस्मि। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे 48 सर्गः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम।